श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओम एकानन्दच्युताकृत्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 5 अध्यायं 8। ओम नमः चंडिकायै। व्यासोवाच तरसा तेत सम्प्राप्य वैकुण्ठं विष्णुवल्लभं तदृश सर्वशोभाढ्यां दिव्यसद्भविराजितं न सारो वापि सरिद्भिश्च संयुतं सुखदं शुभं हंससारसचक्राह्वैः कोचित् पिष्टविराजितं चम्पकाशोककह्लारमन्दारबहुलावृतैः मल्लिकातिलकाम्भ्रातयुधैः सुकुरपकादिभिः कोकिलारवसन्नादैः शिखण्डैः नृत्यरञ्जितैः भ्रमरार वरं यैश्च दिव्यैरूपवनैर्युतं सुनन्दनन्दनाद्यैश्च पार्षदैः भक्तितत्परैः संस्तुवद्भिर्युतं भक्तैः अनन्यभववृत्तिभिः प्रासादैरत्रखचितैः काञ्चनैश्चित्रमण्डितैः अप्रम्लिहैर्विराजद्भिः संयुतं शुभसद्मकैः गायद्भिर्देवगन्धर्वैः नृत्यभिस्रप्सरोगणैः रञ्जितं किन्नरैः शश्वत् रक्तकण्ठैर्मनोहरैः मुनिभिश्च तदा शान्तैः वेदपाठकृतातरैः त्वद्भिश्रुतिसूक्तैश्च मण्डितं सदनं हरेः ते च विष्णुगृहं प्राप्य द्वारपालौ शुभाकृति वीक्ष्योचुर्जय विजयौ हेमयष्टिधरौ स्थितौ गत्वैर्गोप्युभयोर्मध्ये निवेदयत् सङ्गतान् द्वारस्थान् ब्रह्मरुद्राधीन् विष्णुदर्शनलालसान् व्यासोवाच विजयोवाच देवदेव महाराज रमाकान्तसुरारिहन् समागतासुरा सर्वे द्वारि तिष्ठन्ति वै विभो ब्रह्मा रुद्रस्ततेन्द्रश्च वरुणपावको यमः स्तुवन्ति वेदवाक्यैः त्वामरममरादर्शनार्दिनः व्यासोवाच तच्छ्रुत्वा वचनं विष्णुः विजयस्य रमापतिः निर्जगामगृहातूर्णं सुरान् समधिकोत्सवः गत्वा वीक्ष्य हरिर्देवान् द्वारस्थां चृमकर्षितान् प्रीतिप्रवणाय दृष्ट्या प्रीणयामास दुःखितान् प्रणेमुस्ते सुरा सर्वे देवदेवं जनार्दनं तुट्टुविक्ष्य सुरारिघ्नं वाग्भिर्वेदविनिश्चितम् देवावोचुः देवदेव जगन्नाथ सृष्टिस्थित्यन्तकारकः दयाचिन्तो महाराज त्राहि नः शरणागतान् विष्णुर्वाच विशन्तु निर्जरा सर्वे कुशलं कथयन्तु वः आसनेषु किमर्थं वै मिलिता समुपागताः चिन्तातुरागतं जाता विषण्णा तेन मानसाः ब्रह्मरुद्रेण सहिताः कार्यं प्रब्रूत सत्वरं देवावोचुः महिषेण महाराज पीडिता पापकर्मणा असाध्येनाति दुष्टेन वरतृप्तेन पापिना यज्ञभागानसौ पुङ्क्ते ब्राह्मणैः प्रतिपादितान् अमरागिरिदुर्गेषु भ्रमन्ति च भयातुराः वरदानेन दातुः स दुर्जयो मधुसूदनः समर्थोऽसि समुद्धर्तुं दैत्यमाया विशारद गुरुकृष्णवधोपायं तस्य दानवमर्दनदात्रा तस्मै वरो दत्तो ह्यवद्योऽसि नरे किल का स्त्रीत्वेवं विदापबाला या हन्यात्तं शतं रणे उमा वा शचीविद्या का समर्था स्म घातने महिषस्यातिदुष्टस्य वरदानबलादपि विचिन्त्य बुद्ध्या यत्सर्वं मरणस्य कारणं कुरु कार्यं च देवानां भक्तवत्सलभूतर व्यासोवाच श्रुत्वा तद्वचनं विष्णुः तानुवाच हसन्निव युद्धं कृतं पुरास्माभिः तथापि न मृतो हयारिं वरदृप्तं च माया शतविशारदं हन्तुं योग्या भवेन्नारी शक्त्यं शैर्निर्मिताः प्रार्थयन्तु च तेजोम् अशान् स्त्रियो अस्माकं तथा पुनः उत्पन्नैस्तैश्च तेजोम्
आशायस्तैजो शीर्भवेत् यदा आयुधानि वयं दत्पः सर्वे रुद्रपुरोगमाः तस्यै सर्वाणि दिव्यानि त्रिशूलादीनि यानि च सर्वायुधधरा नारी सर्वतेजसमन्विता हनिष्यति दुरात्मानं तं पापं मदगर्वितं व्यासोवाच इत्युक्तवती देवेशे ब्रह्मणो वदनात् ततः स्वयमेवो निःसृतं हरिणा दृष्टं हरेण च महात्मना विस्मितौ तौ महाराज बभूव तरुरुक्रमौ शङ्करस्य शरीरात् निःसृतं महदद्भुतं रौम्यवर्णभूतीव्रं दुर्धर्षं दारुणं महत् भयङ्करं च दैत्यानां देवानां विस्मयप्रदं घोररूपं गिरिप्रख्यं तमोगुणमिवापरं ततो विष्णुशरीरात् तेजोराशिमिवापरं नीलं सत्त्वगुणोपेदं प्रातुरासमहाद्युति ततश्चेन्द्रशरीरात् चित्ररूपं दुरासतमावीरासीत् संवृतं तेजस्सर्वगुणात्मकं कुबेरयमवन्नीनां शरीरेभ्यः समं अन्येषां चैव देवानां शरीरेभ्योऽति अतिभास्वरं निर्गतं तन्महातेजो राशिरासीन्महोज्ज्वलः तं दृष्ट्वा विस्मिता सर्वे देवा विष्णुपुरोगमः तेजोराशिमहादिव्यं हिमाचलमिवापरं पश्यतां तत्र देवानां तेजपुञ्जसमुद्भवा बभूवातिवरा नारी सुन्दरी विस्मयप्रदा त्रिगुणा सा महालक्ष्मीः सर्वदेवशरीरजा अष्टादशभुजा रम्या त्रिवर्णा विश्वमोहिनी श्वेतानना कृष्णनेत्रा संरक्ता तरपल्लवा ताम्रपाणितला कान्ता दिव्यभूषणभूषिता अष्टादशभुजा देवी सहस्रभुजमण्डिता सम्भूता सुरनाश जनमे जयोवाच कृष्णदेव महाभाग सर्वज्ञमुनिसत्तमविस्तरं ब्रूहि तस्यास्त्वं शरीरस्य समुद्भवम् एकीभूतं च सर्वेषां तेजः किं वा पृथक् स्थितम् अङ्गानि चैव तस्यास्तु सर्वतेजोमयानि वा भिन्नभागविभागेन जातानि अङ्गानि यानि तु मुखनासाक्षि भेदेन सर्वत्रैकभवानि च ब्रूहि तद्विस्तरं व्यास शरीराङ्गसमुद्भवं बभूव तस्य देवस्य तेजसो अंगम यत् अद्भुतम् आयुधाभरणादीनि तत्तानि यैर्यथा यदा तत्सर्वं श्रोतुकामोऽस्मि त्वन्मुखाम्बुज निर्गतं न हि तृप्याम्यहं ब्रह्मन् सुधामय सूतोवाच इति तस्य वच श्रुत्वा राज्ञः सत्यवती स्वतः उवाच मधुरं वाक्यं प्रीणयन्निव भूपतिं व्यासोवाच शृणु राजन्महाभागा विस्तरेण ब्रवीमिते यथामति गुरुश्रेष्ठ तस्य देहसमुद्भवं न ब्रह्मा न हरि साक्षान्न रुद्रो न च वासवः याथा तत्तेन तद्रूपं वक्तुमीश कदाचन कथं जानाम्यहं देव्या यद्रूपं यादृशं यतः वाचारम्भणमात्रं तद् उत्पन्नेति ब्रवीमि यत् सा नित्या सर्वदैवास्ते दैवकार्यार्थसिद्धये नानारूपात्वेकरूपा जायते कार्यगौरवात् यथा नटो रङ्गतो नानारूप तथैषा देवकार्यार्थरूपापि स्वलीलया करोति बहुरूपाणि निर्गुणा स्वगुणानि च कार्यकर्मानुसारेण नामानि प्रभवन्ति हि तावत्तगुणयुक्तानि गौणानि सुबहून्यपि तद्वै बुद्ध्यनुसारेण ब्रवीमि नराधिप यथा तेजसमुद्भूतं रूपं तस्या मनोहरं शङ्करस्य च यत्तेजः तेन तन्मुखपङ्कजं श्वेतवर्णं शुभाकारमजायत महत्तरं केशास्तस्यास्तदा स्निग्धायां येन तेजसा भवन् वक्राग्राश्चातिदीर्घा वै मेघवर्णा मनोहराः नयनत्रिदयं तस्या जज्ञे
वक्रे स्निग्धे कृष्णवर्णे सन्त्यव्यो तेजसा भ्रुवौ जाते दिव्यासुतेजस्के कामस्य धनुषीवते वायोश्च तेजसा शस्तौ श्रवणौ शम्भुभूवतौ नातिदीर्घौ नातिह्रस्वौ तोलाविव मनोभुवः तिलपुष्पसमाकारा नासिकासु मनोहरा सञ्जाता स्निग्धवर्णा वै धनदस्य च तेजसा दन्ता शिखरिणा श्लक्ष्णाः कुन्दाग्रसदृशा समाः सञ्जाता सुप्रभाराजन् प्राजापत्येन तेजसा आतरश्चातिरक्तोऽस्याः सञ्जातो अरुणतेजसा उक्तरोष्टस्तथा रम्यः कार्तिकेयस्य तेज जङ्घोरुवरुणा स्यात् तेजसा सम्बभूवतुः निदम्बसतु सञ्जातो विपुलस्तेजसा भुवः एवं नारी शुभाकारा स्वरूपा विसुस्वरा सुपृशं समुत्पन्ना तथा राजंस्तेजोराशु समुद्भवा तां दृष्ट्वा सृष्टु सर्वाङ्गीं सुततिं चारुलोचनां मुदं प्रापुसुरा सर्वे महिषेण प्रपीडिताः विष्णुस्त्वाः सुरान् सर्वान् भूषणान् यायुतानि च प्रयच्छन्तु शुभान् यस्यै देवा सर्वाणि सम्प्रतं स्वायुधेभ्य समुत्पाद्य तेजोयुक्तानि सत्वराः समर्पयन्तु सर्वेभ्यः दिव्यै नानायुधानि वै इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे देव्या स्वरूपोद्भव वर्णनं नाम अष्टमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।